श्री शिवरक्षा स्तोत्रम। शिवरक्षा स्तोत्र एक ऐसा स्तोत्र है जो भगवान शिव की शरण में आने वाले भक्तों को अनेक प्रकार से लाभ प्रदान करता है। यह स्तोत्र न केवल भौतिक सुख समृद्धि प्रदान करता है बल्कि आध्यात्मिक उन्नति का मार्ग भी प्रशस्त करता है। यह स्तोत्र भक्तों को सभी प्रकार के संकटों, दुखों और नकारात्मक शक्तियों से बचाता है। भगवान शिव अपने भक्तों को हमेशा सुरक्षित रखते हैं। शिव रक्षा स्तोत्र का पाठ नियमित करने से मन शांत होता है और तनाव कम होता है। यह स्तोत्र भक्तों को आंतरिक शांति और सुख प्रदान करता है। यह माना जाता है कि शिव रक्षा स्तोत्र का पाठ करने से भक्तों की सभी मनोकामनाएं पूरी होती हैं। भगवान शिव अपने भक्तों की सभी मनोकामनाएं पूर्ण करते हैं। यह स्तोत्र भक्तों को आध्यात्मिक विकास की ओर अग्रसर करता है। यह भक्तों को भगवान शिव के करीब लाता है और मोक्ष का मार्ग भी दिखाता है। यह स्तोत्र भक्तों के आसपास सकारात्मक ऊर्जा का वातावरण बनाता है, जिससे उनके जीवन में सकारात्मक परिवर्तन आते हैं। शिव रक्षा स्तोत्र का पाठ नियमित करने से भक्तों का आत्मविश्वास बढ़ता है और वे जीवन की चुनौतियों का सामना करने में सक्षम होते हैं। तो आइए भगवान शिव की शरण को ग्रहण करते हुए इस पावन स्तोत्र को श्रद्धा और भक्ति के साथ में श्रवण करते हैं। श्री शिव रक्षा स्तोत्रम विनियोगः श्री गणेशाय नमः। अस्य श्री शिव रक्षा स्तोत्र मंत्रस्य याज्ञवल्क्य ऋषिः श्री सदाशिवो देवता अनुष्टुप् छन्दः श्री सदाशिव प्रीत्यर्थं शिव रक्षा स्तोत्र जपे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन् नरः। गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा। घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकंधरः। श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः। भुजौ भूभार संहर्ता करौ पातु पिनाकदृक्। हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटी व्याघ्राजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागत वत्सलः। गुरु महेश्वरः पातु जानुनी जगदीश्वरः। जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः। चरणौ करुणा सिंधु सर्वांगानि सदाशिवः। एतां शिवलोपेतां रक्षां यः सुकृती पठेत् सा भूत्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यास् त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कंठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्य तथा लिखत्। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन् नरः। गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने
मदनध्वंसी कर्णो सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरांसितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटी व्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः गुरु महेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणं करुणासिन्धु सर्वाङ्गानि सदाशिवः एतां शिवलोपेतां रक्षां यः सुकृती पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्य तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरांसितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटी व्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः गुरु महेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणं करुणासिन्धु सर्वाङ्गानि सदाशिवः एतां शिवलोपेतां रक्षां यः सुकृती पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्य तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरांसितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभारसंहर्ता
करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः गुरुमहेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धु सर्वाङ्गानि सदाशिवः एतां शिवलोपेतां रक्षां यः सुकृती पठेत् सा भूत्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्य तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः गुरुमहेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धु सर्वाङ्गानि सदाशिवः एतां शिवलोपेतां रक्षां यः सुकृती पठेत् सा भूत्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्य तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः गुरुमहेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता
गुल्फौ पातु गणाधिपः चरणं करुणासिन्धु सर्वाङ्गानि सदाशिवः एतां शिवलोपेतां रक्षां यः सुकृती पठे सा भूत्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्य तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठे नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणं करुणासिन्धु सर्वाङ्गानि सदाशिवः एतां शिवलोपेतां रक्षां यः सुकृती पठे सा भूत्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्य तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठे नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणं करुणासिन्धु सर्वाङ्गानि सदाशिवः एतां शिवलोपेतां रक्षां यः सुकृती पठे सा भूत्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात्
अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्य तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन् नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धु सर्वाङ्गानि सदाशिवः एतां शिवलोपेतां रक्षां यः सुकृती पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्य तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन् नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धु सर्वाङ्गानि सदाशिवः एतां शिवलोपेतां रक्षां यः सुकृती पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्य तथा लिखत् चरितं देवदेवस्य
महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन् नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः गुरुमहेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धु सर्वाङ्गानि सदाशिवः एतां शिवलोपेतां रक्षां यः सुकृती पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्य तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन् नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः गुरुमहेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धु सर्वाङ्गानि सदाशिवः एतां शिवलोपेतां रक्षां यः सुकृती पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्य तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन् नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी
कर्णो सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरांसितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटी व्याघ्राजिनांबरः शक्तिनी पातु दीनार्त शरणागतवत्सलः गुरु महेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणं करुणासिन्धु सर्वांगानि सदाशिवः एतां शिवलोपेतां रक्षां या सुकृति पठे सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्य तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरांसितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटी व्याघ्राजिनांबरः शक्तिनी पातु दीनार्त शरणागतवत्सलः गुरु महेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणं करुणासिन्धु सर्वांगानि सदाशिवः एतां शिवलोपेतां रक्षां या सुकृति पठे सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्य तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरांसितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभारसंहर्ता
करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणं करुणासिन्धु सर्वाङ्गानि सदाशिवः एतां शिवलोपेतां रक्षां यः सुकृती पठे सा भूत्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्य तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठे नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणं करुणासिन्धु सर्वाङ्गानि सदाशिवः एतां शिवलोपेतां रक्षां यः सुकृती पठे सा भूत्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्य तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठे नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता
गुल्फौ पातु गणाधिपः चरणं करुणासिन्धु सर्वाङ्गानि सदा शिवः एतां शिवलोपेतां रक्षां यः सुकृती पठेत् सा भूत्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्य तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः गुरुमहेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणं करुणासिन्धु सर्वाङ्गानि सदा शिवः एतां शिवलोपेतां रक्षां यः सुकृती पठेत् सा भूत्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्य तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः गुरुमहेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणं करुणासिन्धु सर्वाङ्गानि सदा शिवः एतां शिवलोपेतां रक्षां यः सुकृती पठेत् सा भूत्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात्
अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्य तथा लिखत्। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा। घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरांसितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धु सर्वाङ्गानि सदाशिवः। एतां शिवलोपेतां रक्षां यः सुकृती पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्य तथा लिखत्। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा। घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरांसितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धु सर्वाङ्गानि सदाशिवः। एतां शिवलोपेतां रक्षां यः सुकृती पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्य तथा लिखत्।